तत्पश्चात् आसनशुद्धिः ॐ पृथिवी त्रयावृता लोका देवी त्वं विष्णुनाभिधा त्वं च धारय मां देवी पवित्रं गुरुजासनम् आसनशुद्धिः कुर्यात् तत्पश्चात् तिलकधारणं स्वस्ति शुभाय ललाटे भस्मं कुर्यात् ॐ आदित्यावसूरुद्रा विश्वे देवा मरुत्तरा तिलकं तु प्रयच्छन्तु धर्मकामार्थसिद्धये तिलकधारणं कुर्यात् तत्पश्चात् शिखाबन्धनं भूमारितो वेदनयेवार आयुतिवा कृतवोऽयन्तु विश्वतो दुःखासो अपरीतास उद्भिदा धीवायदीयतां धीवानां गुरातिरभिन निवर्ततां मा धीवानां गुं शतमुपसिं पूर्वयानि विदाहुमहे वयं भगत् विक्रमदितिं दक्षमभिरं मा अयमलं वरुणग्रन्थो मम शिला सरस्वतीना शुभगामय शरदा धन्नो भातो मयो विरातु वेदगन्तं माता पितरि पिताजिरितं कृष्णायुगं